वासुदेवाय। कृष्णं नारायणं वन्दे, कृष्णं वन्दे व्रजप्रियं, कृष्णं द्वैपायनं वन्दे, कृष्णं वन्दे पृथासुतम्। नमो नमः। श्रीमद्भागवत महापुराणस्य अध्ययनार्थम् अस्मिन् उपक्रमे भवतां हार्दं स्वागतम्। गतपाठे वयं द्वितीयं श्लोकं पठितवन्तः। अस्मिन् पाठे तृतीयं चतुर्थं च श्लोकं पठिष्यामः। नैमिषारण्ये शौनकमहर्षेः निवेदनम्। नैमिषे सूतमासीनम् अभिवाद्य महामतिं कथामृतरसास्वाद कुशलः शौनको ब्रवीत्। पदच्छेदः। नैमिषे सूतम् आसीनम् अभिवाद्य महामतिं कथामृतरसास्वादकुशलः शौनकः अब्रवीत्। पदपरिचयः भावार्थः च। नैमिषे इति अकारान्तनपुंसकलिङ्गस्य नैमिष इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं रूपं नैमिषक्षेत्रे इति भावः। सूतम् इति अकारान्तपुंलिङ्गस्य सूत इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं बादरायणशिष्यं सूतमहर्षिम् इति भावः। आसीनम् इति अकारान्तपुंलिङ्गस्य आसीन इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं उपविष्टम् इति भावः। अभिवाद्य इति कृदन्तम् अव्ययम् प्रणम्य इति भावः। महामतिम् इति इकारान्तपुंलिङ्गस्य महामति इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं महाज्ञानिनम् इति भावः। कथामृतरसास्वादकुशलः इति अकारान्तपुंलिङ्गस्य कथामृतरसास्वादकुशल इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं कथास्वरूपस्य अमृतस्य आस्वादने कुशलः इति भावः। शौनकः इति अकारान्तपुंलिङ्गस्य शौनक इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं शौनकमहर्षिः इति भावः। अब्रवीत् इति ब्रूयि व्यक्तायां वाचि इति परस्मैपदिनः धातोः लङ् लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम् उक्तवान् इति भावः। अन्वयः। नैमिषे आसीनं महामतिं सूतम् अभिवाद्य कथामृतरसास्वादकुशलः शौनकः अब्रवीत्। भावार्थः। नैमिषारण्ये आसीनं महाज्ञानिनं सूतमहर्षिं प्रणम्य कथास्वरूपस्य अमृतस्य आस्वादने कुशलः शौनकमहर्षिः उक्तवान्। भावप्रकाशः।
सूतमहर्षिः व्यासस्य शिष्येषु अन्यतमः शिष्यः आसीत्। सः महर्षेः व्यासस्य एव सन्निधौ सम्पूर्णस्य इतिहासस्य पुराणानां च श्रवणं कृतवान् आसीत्। अत एव सः महाज्ञानी आसीत्। शौनकमहर्षिः जानाति स्म यत् सूतमहर्षिः सर्वविधपौराणिककथाः जानाति। भगवत्कथानां श्रवणकर्ता मनुष्यः मुक्तिस्वरूपं परमं पुरुषार्थं प्राप्नोति। अतः यदा नैमिषारण्ये सूतमहर्षिः उपविष्टः आसीत् तदा भगवत्कथानां रसास्वादने कुशलः शौनकमहर्षिः सूतमहर्षिं प्रणम्य तम् उक्तवान्। भावार्थ: नैमिषारण्य में बैठे हुए महाज्ञानी सूत महर्षि को प्रणाम करके कथारूपी अमृत का आस्वादन करने में कुशल शौनक महर्षि ने उनसे कहा। भाव प्रकाश: सूत जी व्यास जी के शिष्यों में अन्यतम थे। उन्होंने महर्षि बादरायण की ही सन्निधि में संपूर्ण इतिहासों तथा पुराणों का श्रवण किया था। इसीलिए वे महाज्ञानी थे। शौनक महर्षि जानते थे कि सूत महर्षि सभी पौराणिक कथाओं को जानते हैं। भगवत कथाओं का श्रवण करने वाला मनुष्य मुक्ति रूपी परम पुरुषार्थ को प्राप्त कर लेता है। इसलिए जब नैमिषारण्य में सूत महर्षि बैठे हुए थे तब भगवत कथा के रसास्वादन में कुशल शौनक महर्षि ने सूत महर्षि को प्रणाम करके उनसे कहा। शौनक उवाच अर्थात शौनक महर्षि उक्तवान्। चतुर्थं श्लोकम् उच्चारयामः। अज्ञानध्वान्तविध्वंस कोटिसूर्यसमप्रभ सूताख्याहि कथासारं मम कर्णरसायनम्। पदच्छेदः। अज्ञानध्वांत विध्वंस कोटि सूर्य समप्रभ सूत आख्याहि कथासारं मम कर्णरसायनम्। पदपरिचयः। भावार्थः च अज्ञानध्वांत विध्वंस कोटि सूर्य समप्रभ इति अकारांत पुंलिंगस्य अज्ञानध्वांत विध्वंस कोटि सूर्य समप्रभ इति शब्दस्य संबोधन प्रथमा विभक्तेः एकवचनान्तं रूपम्। अज्ञानस्वरूपम् अंधकारं दूरीकर्तुं कोटिसूर्य कान्तिसम्पन्न इति भावः। सूत इति अकारांत पुंलिंगस्य सूत इति शब्दस्य संबोधन प्रथमा विभक्तेः एकवचनान्तं रूपम्। हे सूत महर्षे इति भावः। आख्याहि इति आङ् उपसर्गपूर्वकस्य ख्या प्रकथने इति परस्मैपदिनः धातोः लोट्लकारस्य मध्यमपुरुषस्य एकवचनान्तं रूपम्। कथय इति भावः। कथासारम् इति अकारांत पुंलिंगस्य कथासार इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपम्। कथायाः सारम् इति भावः। मम इति सर्वनाम्नः दकारान्तस्य अस्मद् इति शब्दस्य षष्ठी विभक्तेः एकवचनान्तं रूपम्।
मम शौनकस्य इति भावः। कर्णरसायनम् इति अकारान्त नपुंसकलिङ्गस्य कर्णरसायन इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपम्। कर्णयोः कृते रसायनम् इव इति भावः। अन्वयः। अज्ञानध्वान्तविध्वंसकोटिसूर्यसमप्रभ सूत मम कर्णरसायनं कथासारम् आख्याहि। भावार्थः। अज्ञानस्वरूपम् अंधकारं दूरीकर्तुं कोटिसूर्याणां कान्त्या सम्पन्न हे सूतमहर्षे, मम कर्णयोः कृते रसायनम् इव कथासारं कृपया मां श्रावयतु। भावार्थ। अज्ञान रूपी अंधकार को दूर करने के लिए करोड़ों सूर्यों के समान कांति संपन्न हे सूत जी, मेरे कानों के लिए रसायन के समान कथाओं के सार भाग को कृपया आप मुझे सुनाइए। अस्मिन् पाठे वयं तृतीयं चतुर्थं च श्लोकं पठितवन्तः। अग्रिमे पाठे पंचमं षष्ठं च श्लोकं पठिष्यामः। इयं भगवतः श्रीहरेः वाङ्मयी मूर्तिः, अतः अस्याः पूजा अपि वाङ्मयी एव भवेत् इति हेतोः अयम् उपक्रमः संकल्पितः वर्तते। भगवतः अस्यां वाङ्मयपूजायां सर्वेऽपि हरिभक्ताः संलग्नाः भवेयुः। शान्तिमन्त्रं वदामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः।